श्रीगुरुभ्यो नमः। श्रीरामचन्द्रगुरुभ्यो नमः। नमस्ते। इदानीं विश्वनतरविषयः तस्य चिन्तनम् अयं घटः इति ज्ञानं उत्पन्नं। प्रथमज्ञानम् उत्पन्नम् अयं घटः भवति। किन्तु किं भवति तदुत्तरक्षणे इदं घटज्ञानम् अप्रमा इति ज्ञानं। ज्ञानम् उत्पन्नम् अयं घटः तत्तु अप्रमा भ्रमरूपम् इति ज्ञानं। शास्त्रीयविषयता ग्राह्यपदे ग्रहपदेन द्वितीयज्ञानमपि ग्राह्यभ्यो भवति। स्वप्रामाण्यं स्वाश्रयं ज्ञानं तत् विषयग्राह्यपदेन द्वितीयं इदं घटज्ञानम् अप्रमा इति ज्ञानमपि स्वीकर्तुं शक्यते। स्वघटत्ववद्विशेष्यकत्वावचेन घटत्वप्रकारक ज्ञानस्वरूपप्रामाण्यं। स्वाश्रयः अयं घटः इति ज्ञानं तस्य प्रामाण्यस्य आशयः। स्वाश्रयविषयकग्रहः इदं घटविषयकज्ञानम् अप्रमा तदपि स्वीकर्तुं शक्यते। स्वाश्रयविषयकग्रहः इदं घटविषयकज्ञानम् अप्रमा इति तदपि स्वीकर्तुं शक्यते। प्रथमं ज्ञानं किं भवति? भ्रमारूपज्ञानम् अयं घटः इति। द्वितीयज्ञाने प्रकारविधया अप्रामाण्यं। विशेष्यविधया पूर्वोत्पन्नं च ज्ञानं भवति। ज्ञानं भवति विशेष्यम्, अप्रामाण्यं भवति प्रकारः। इदं ज्ञानं परमात्मकं पूर्वोत्पन्नं ज्ञानम् अप्रमा इति ज्ञानं तु परमात्मकमेव भवति। तद्वति तत्प्रकारत्वम् इति प्रामाण्यं द्वितीयज्ञानं भवति। अप्रामाण्यस्य अधिकरणे प्रथमज्ञाने अप्रामाण्यं प्रकारविद्या भवति। अप्रामाण्यम् अधिकरणम् अप्रामाण्यं प्रकारविद्या। इदं ज्ञानम् अधिकरणम् इत्युक्ते विशेष्यं, प्रकारविद्या अप्रामाण्यमेव भासते। इदं ज्ञानम् अप्रामाण्यवत् विशेष्यते, अप्रामाण्यप्रकारकज्ञानत्ववत् इति तु प्रकारविद्या भासते। इदं ज्ञानं तु प्रमारूपम्। अस्मिन् अप्रामाण्य ज्ञानं प्रकारविधया भासते चेत् न जातरूपम्। अत्र द्वितीयज्ञानम् अस्ति खलु, पूर्वोत्पन्नं ज्ञानम् अप्रमा इति प्रमारूपं ज्ञानं तत्तु तत्र अप्रामाण्यज्ञानं प्रथमज्ञानं प्रकारविधया भासते। तत्र न जातिरूपं, यतः केवलं घटत्वमेव न भासते खलु, तत्र सम्पूर्णं भासते। कथम्? अप्रामाण्यवद्विशेषिक अप्रामाण्यवत् प्रकारक ज्ञानत्ववत् इति भासते। अतः सखण्डं भवति। तथा सति सर्वत्रापि अप्रामाण्यमेव प्रकारविधया भासते वा इति शङ्का भवितुम् अर्हति। अत्र घटत्व अभाववति घटत्वप्रकारकज्ञानत्वमेव अप्रामाण्यस्य रूपम्। द्वितीयं ज्ञानं प्रमारूपं। प्रमायां विद्यमानं प्रामाण्यं तद्वत् तत्प्रकारकज्ञानत्वं। तत्र सर्वत्र प्रकारीभूतः धर्मः एव स्वीक्रियते अस्माभिः। घटत्व अभाववद्विशेष्यत घटत्वप्रकारकत्वं प्रकारविद्या प्रथमज्ञानं खलु भासते। तत्र प्रथमज्ञानं प्रकारविद्या सम्पूर्णज्ञानं तत्र प्रकारविद्या भासते। तत्र घटत्वाभाववद्विशेष्यत घटत्वप्रकारत्वं तत्र भाष्यते। तद्विशेष्यक तत्प्रकारता इत्युक्ते तद्वति तत्प्रकारकत्वं। तद्वति इत्युक्ते तद्विशेष्यत तत्प्रकारत्वं। तद् इत्युक्ते घटत्वाभाववद् विशेष्यत घटत्वप्रकारक ज्ञानत्ववद् विशेष्यत घटत्वाभाववद् विशेष्यत घटत्वप्रकारक ज्ञानत्वम् इति प्रामाण्यं। तद्वद् विशेष्यत तत्प्रकारक ज्ञानत्वं। तद्वत् ज्ञानत्ववत् विशेष्यं भवति। तत्प्रकारकत्वं घटत्वाभाववद् विशेष्यत घटत्वप्रकारक ज्ञानत्वं भवति। तद्विशेष्यकत्वम् इत्युक्ते घटत्वाभाववद् विशेष्यक घटत्वप्रकारक ज्ञानवत् इति विशेष्यत्वं। तत्प्रकारक ज्ञानत्वं किं भवति? घटत्वाभाववद् विशेष्यक घटत्वप्रकारक ज्ञानत्वं तदेव भवति। ज्ञानवत् भवति विशेष्यत्वं, ज्ञानत्वं भवति तत्प्रकारक ज्ञानत्वं। तथा च द्वितीयज्ञाने विद्यमानं प्रामाण्यं किं भवति? घटत्वाभाववद् विशेष्यक
घटत्वप्रकारक ज्ञानवद्विशेष्यक घटत्वाभाववद्विशेष्यक घटत्वप्रकारक ज्ञानत्वम् अप्रामाण्यघटितं वर्तते तथा प्रथमज्ञानम् अप्रामाण्यमेव खलु तद् घटितमेव खलु द्वितीयं ज्ञानं प्रमादवति द्वितीयज्ञानस्य अनुव्यवसायः किं भवति पूर्वोत्पन्नं ज्ञानम् अप्रमा इति ज्ञानवानहम् इति अयं घटः प्रथमज्ञानम् अप्रामाण्यरूपम् पूर्वोत्पन्नं ज्ञानम् अप्रमा इति द्वितीयज्ञानं प्रमाणरूपं प्रामाण्यम् अस्मिन् प्रामाण्ये स्वतोग्राह्यत्वस्य समन्वयः न भवति यतः सर्वविधं प्रामाण्यं स्वतोग्राह्यं तदा द्वितीयज्ञानप्रामाण्यस्यापि स्वतोग्राह्यत्वं सिद्ध्यत्येव खलु इति प्रश्नः स्वतोग्राह्यता इत्युक्ते अत्र किमर्थं स्वाश्रयविषयक ग्रहजनक अप्रामाण्य अग्राहक सामग्रीजन्य यावद्ग्रहविषयकम् इत्युक्ते स्व इत्युक्ते द्वितीयज्ञाने विद्यमानं प्रामाण्यम् अप्रामाण्यवत् प्रथमज्ञानमेव प्रकारवत् खलु अप्रामाण्यवत् विशेष्यक अप्रामाण्य प्रकारक ज्ञानत्वम् अप्रामाण्यवत् विशेषिका इत्युक्ते घटत्ववद् विशेष्य अप्रामाण्य प्रकारक ज्ञानत्वं घटत्वप्रकारक ज्ञानम् स्वाश्रयः किं भवति तस्य आश्रयः ज्ञानं पूर्वोत्पन्नं ज्ञानम् अक्रमा इति अनुव्यवसायजनिका सामग्री किं भवति व्यवसायादिघटिका सामग्री अनुव्यवसायजनिका सामग्री सर्वमपि सदा व्यवसायादिघटिका सामग्र्या एव भवति अस्यां सामग्र्याम् यदि अप्रामाण्यग्राहकत्वम् इति विशेषणं चेत् किं भवति अप्रामाण्यग्राहजनकत्वाभावः अप्रामाण्यग्राहस्य जनकत्व अभावः एव भवति एतया सामग्र्या यत् ज्ञानम् उत्पद्यते तत्र विषयीभूतं प्रामाण्यम् अप्रामाण्यघटितमेव खलु अर्थात् प्रामाण्यत्व घटकीभूत अप्रामाण्यत्वस्यापि ग्रहणं भवति प्रथमज्ञानेन घटकीभूत द्वितीयज्ञान अर्थात् प्रामाण्यत्व घटकीभूत द्वितीयज्ञान घटकीभूत प्रथमज्ञानत्वस्यापि ग्रहणं तथा सति अप्रामाण्यग्रहविषयक ग्रहजनकत्वं सामग्र्याम् अत्र येयापि सामग्र्या प्रामाण्यग्रहः उत्पादनीयः सः सर्वोऽपि किं भवति ग्रहः अप्रामाण्यग्रहविषयः एव भवति तत्र गम्यते स्वाश्रयविषयग्रहजनिक अप्रामाण्यविषयकग्रहजनिका सामग्री अप्रसिद्धा भवति तादृशसामग्रीजन्यग्रहः अपि अप्रसिद्धः एव भवति तद्विषयत्वमपि अप्रसिद्धः भवति इत्युक्ते तदनन्तरम् अद्य पाठे आचार्याः वदिष्यन्ति नमः सर्वेभ्यः धन्यवादाः।